श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीशनैश्वराय नमः। अथ श्रीशनैश्वरस्तोत्रम्। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्वरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायाशुतोऽवतु। कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्वरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठेन्नित्यं शौरेर्नाम बलैर्युताम्। सुखी पुत्री चिरायुष्स स भवेन्नात्र संशयः। ॐ शौरिः शनैश्वरः कृष्णो नीलोत्पलनिभः शनी। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शितिकण्ठनिभो नीलच्छाया हृदयनन्दनः। कालदृष्टिकोटराक्षः स्थलरोमा बलिमुखः। दीर्घो नीर्मासगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घस्मस्रजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा। शशी मरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्यदायकः। छायाशुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। स्थिरासनः स्थितिर्गति महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयितः त्रयोदशितिथिप्रियः। तिथ्यात्मा तिथिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभु। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभावदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छिवः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां शौरेच्छायासुतस्य च
पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान् यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधात्पन्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्वरः दत्त्वा राज्ञे वरं कामं शनिस्सान्तर्दधेत्तदा इति श्रीभविष्यपुराणे शनैश्चरस्तोत्रं सम्पूर्णम्। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायाशुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौरेर्नाम बलैर्युताम् सुखी पुत्री चिरायुष्स स भवेन्नात्र संशयः ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शितिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिकोटराक्षः स्थलरोमा बलिमुखः दीर्घो नीर्मासगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घस्मस्रजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः।
क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थितिर्गति महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयितः त्रयोदशितिथिप्रियः तिथ्यात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभु शमी पुष्पप्रियः श्यामस्त्रैलोक्याभावदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छिवः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य च पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान् यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधात्पन्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्वरः दत्त्वा राज्ञे वरं कामं शनिस्सान्तर्दधे तदा। इति श्रीभविष्यपुराणे शनैश्चरस्तोत्रं सम्पूर्णम्। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौरेर्नाम बलैर्युताम् सुखी पुत्री चिरायुस्स भवेन्नात्र संशयः। ॐ शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनी
शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शितिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिकोटराक्षः स्थलरोमाबलीमुखः दीर्घो नीर्मासगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घस्मस्रजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः स्थिरासनः स्थितिर्गति महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयितः त्रयोदशितिथिप्रियः तिथ्यात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभु शमी पुष्पप्रियः श्यामस्त्रैलोक्याभावदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छिवः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य च पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान् यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरेस्तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधात्मन्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्वरः दत्त्वा राज्ञे वरं कामं सनिस्सान्तर्दधेत्तदा इति श्रीभविष्यपुराणे
शनैः स्तोत्रं सम्पूर्णम्।